స్టార్ట్ చేయి. ఇంట్రడక్షన్ చెప్పు. నీ పేరు, మమ్మీ పేరు. My name is Jay Guru Datta. My name is Chanvi Kulkarni. I am studying in junior KG. My father's name is Arun Kulkarni. My mother's name is Soumya. Om And your Shri teacher's name? my teacher's name is Purnima ma'am. Om Shri Paramatmane Namaha. Yeah, very good. Just wait. I'll ask now from the middle of the chapter. You go on until I tell you to stop. Okay? Yeah. Atra shura maheshwasaha. अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युधानो विराटश्च द्रुपदश्च महारथः दुष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुचित् कुन्तिभोजश्च Hmm. शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः Up. Sarva eva maharathaha. अस्माकं तु Okay, विशिष्टा okay, wait. Aparyaptam tadasmakam. अपर्याप्तं तदस्माकं फलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषाम् बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा भागवमस्थिताः भीष्मवेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् Hmm. वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दन्मौ प्रतापवान् Ananta Vijayam Raja. अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः देवश्च सुघोषमणिपुष्पकौ Hmm. काश्यश्च परमेश्वासः शिखण्डी च महारथः Hmm. दुष्टद्युम्नो विराटश्च शार्ङ्गकिश्चापराजितः द्रुपदो द्रौपदेयाश्च शल्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान्दन्मुः पृथक् पृथक् Atha vyavasthitan drishtva. अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच दृष्ट्वे Tenayo. सेनयोरुभयोर्मध्ये Hmm. स्थापय मेच्युता यावदेता निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे Krupaya parayavishtaha. कृपया परयाविष्टः ऋषीदन्दिदमब्रवीत् अर्जुन उवाच Hmm. दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपटुश्च शरीरे मे Hmm. रोमहर्षश्च जायते गाण्डीवं स्त्रंशते हस्तात् वक्षेव परिदह्यते न च Yadyapyetena pashyanti. यद्यपेतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषम् मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषम् प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः
धर्मे नस्ते कुलं कृष्णम् अधर्मो भवत्युत अधर्मा अहिंसा सत्यमक्रोधः సారీ 1 సెకండ్ 14th కదా. వన్ సెకండ్ మమ యోనిర్మహద్బ్రహ్మ मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं शम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः बीजप्रदः पिता सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् రజస్తమశ్చాభిభూయ रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाशोपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युता लोभः प्रवृत्तिरारम्भः कर्मणामसमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतसभा अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च रजस्ये तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहवृत् तरोतमविदान् लोकान् अमलान् प्रतिपद्यते गुणानेतानतीत्यत्रीन् गुणानेतानतीत्यत्रि देही देह समुद्भवान् स्वजनं యు టెల్ అగైన్ గుణానేతానతీత్యత్రీన్ देही देह समुद्भवान् स्वजनं జన్మ మృత్యు जरा दुःखै विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचार्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समुदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियोऽधीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रादिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते ఓకే యజంతే సాత్వికా దేవాన్ यजन्ते सात्विका देवान् यक्षदक्षांसि राजसाः प्रेतान् भूतगणां साङ्गे यजन्ते तामसा जनाः अस्सास्त्रभित्तं घोरं तप्यन्ते एतपो जनाः दम्भ अहङ्कारसंयुक्ताः कामरागबलान्विताः कषयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं यज्ञस्तपस्तथा धनं తేషాం
तेषामिष्ट तेषां भेद शृणु చాలు. आयुष्यत्वबला విధిహీనమసృష్టాన్నం. विधिहीनमसृष्टानं मंसहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते शत्कारम् ఆ? एव द्विजगुरुप्राज्ञ पूजनं शौचमार्जवम् ఉమ్. ब्रह्मचर्यं हिंसा सा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं स्वाध्यायाभ्यसनं चैव स्वाध्यायाभ्यसनं चैव वामयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते అదేశకాలే యద్దానం. अदेशकाले यज्ञदानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसनुदातुतं दातव्यम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा यज्ञाश्च विहिताः पुरा तस्मादोदितावृत्या यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम् అశ్రద్ధయాహుతం దత్తం. अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् अच्युत्युच्यते पातानत् तत्रेज्ञनो हि हा ఉమ్. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः ఓకే, చాలా బాగా చెప్పానండి. వెరీ గుడ్. सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः ఓకే, వెరీ వెరీ వెల్ డన్. బాగా చెప్పావు. షల్ వి క్లోజ్? Thank you. యా, ఓకే నాన్న.